श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीकोदण्डपाणिकरुणास्तुतिः। वन्दे वेङ्कटेशार्यं वत्सवंशशिरोर्मणिं वात्स्यश्रीवरदाचार्यतनयं करुणानिधिं श्रीदम्बबाजां परिहर्तुमीक्षां पादं हरे संश्रयितुं सदैव बीदम्बवं द्रावयितुं जवेन कोदण्डपाणेः करुणां नतोऽस्मि। रघुवरकर्णे करुणा तव यदि पुरतस्तदा किमस्त्यर्थं प्रभुरपि जगतां महितः स तु भवति नुतो भवत्पदत्वेन नेदं जगत्हरिरवेत् न च तं स्वयं सः श्रीदं पदं भवति नो भविनां च तस्य मोदं परं कथमुपैतु जनः च सर्व कोदण्डपाणिकरुणे करुणां विना ते अहो मे सम्मोहो भवति सति लब्धो दयदये प्यदारे श्रीदारे कृपणमिह कञ्चित् श्रितवतः य एष स्वप्रीत्यै निहितमपि मिथ्यास्तववचः तथा तथ्यं मत्वा न गणयति कञ्चित् परमपि भ्रान्तः श्रान्तस्थयताहं कृपणमुखसुखालोकलिप्सुस्तदीया वासाभासे वसन्तन् मुदुमुदयितुं तत्र चित्राण्यवोचं मन्दो मन्दामृताद्रि भवधन गधया पाङ्गसङ्गादृतरस्त्वं मुक्त्वा मुग्धं मुखं ते मुदमपि सदनं रामचन्द्रः क्षमस्व सायं प्रातः सुधर्मं तव मुखकमलास्वादनं कर्म नित्यं त्यक्त्वा सेवां त्वाङ्ग्रयोरपि निखिलफलापादिनीं रामचन्द्र मुग्धः कश्चित् श्रितोऽहं विभुरिति कृतधीः तस्य सम्पत्तिवृद्धिं वाञ्छन्नच्छन् सदा तत् सदनमपि तथा ह्याचितो वञ्चितोऽस्मि। सुधामनि सुधामनि क्षपितदुर्गते सद्गते किमत्र भवति स्थिते प्रभुवरेऽप्युदारे परं नरं श्रयितुमाश्रयन्नहमहो महामोहतः परं यदि तवोदयो मयि तदा दयेता इति आदावाश्रित्य कृच्छात् कथमपि समयं प्राप्य चोक्ते निजार्थे पश्चात् भवद्वित्युपजनितदराशे स्थिराशे धरेशे नालं ह्यायो व्ययायाश्रितैः बहुल कालमीक्षस्व कच्चित् कष्टं स्पष्टं वृतेव्यं वदति जनयसि प्रार्थनां रामचन्द्र अन्यादृक्षमदीयदिव्य सुषमा सेवाक्रिया दक्षिणे प्रध्वस्ता किल कल्मषे नतजने पाश्चन्त्य सेवाफलं किं कुर्यामति चिन्तये स तु ममाजानन् मनो याचते निःशेषा गहतिं मुहुर्मुहुरिति स्मेरोसि सीतापते इति श्रीकोदण्डपाणिकरुणास्तुतिः समाप्ता।